कमलाभ्यां चूडालङ्कृतशशिकलाभ्यां निजतपः फलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे। शिवाभ्यामस्तोकत्रिभुवनशिवाभ्यां हृदि पुनः भवाभ्यामानन्दस्फुरदनुभवाभ्यां नतिरियम्। गलन्ती शम्भो त्वच्चरितसरितः किल्पिशरजो दलन्ती धीकुल्या सरणिषु पतन्ती विजयताम्। तिषन्ती संसारभ्रमणपरितापोपशमनम् वसन्ती मच्चेतो ह्रदभुवि शिवानन्दलहरी। त्रैवेद्यं हृद्यं त्रिपुरहरमाध्यं त्रिनयनं जटाभारोदारं चलदुरगहारं मृगधरं महादेवं देवं मयि सदय भावं पशुपतिं चिदालम्बं साम्बं शिवमतिविडम्बं हृदि भजे। सहस्रं वर्तन्ते जगति विबुधाः क्षुद्रफलदाः न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलम्। हरिब्रह्मादीनाम् अपि निकटभाजामसुलभम् चिरं याचे शम्भो शिव तव पदाम्बोजभजनम्। स्मृतौ शास्त्रे वैद्ये शकुनकविता गानफणितौ पुराणे मन्त्रे वा स्तुतिनटनहास्येष्वचतुरः कथं राज्ञां प्रीतिः भवति मयि कोऽहं पशुपते पशुं मां सर्वज्ञ प्रथित कृपया पालय विभो।